శ్రీ లక్ష్మీ హృదయ స్తోత్రం పఠించిన లేదా విన్న సర్వ సంపదలను ప్రసాదించేటువంటి స్తోత్రము ఎంతో మహిమాన్వితమైనది. ఎలాంటి రుణ బాధలు ఉన్నా, ఆర్థిక కష్టాలున్నా ఈ స్తోత్ర పారాయణం చేయటం వలన వాటి నుంచి విముక్తి లభిస్తుంది. హస్తద్వయేన కమలే ధారయంతీం స్వలీలయా హారనూపుర సంయుక్తాం లక్ష్మీం దేవీం విచింతయే. మనస్ఫూర్తిగా లక్ష్మీదేవిని ధ్యానం చేసుకొని స్తోత్ర పారాయణాన్ని ప్రారంభిద్దాం. వందే లక్ష్మీం పరమశివమయీం శుద్ధ జంబూనదాభాం తేజోరూపాం కనకవసనాం సర్వభూషోజ్వలాంగీం బీజాపూరం కనకకలశం హేమపద్మం దధానాం ఆద్యాం శక్తిం సకలజననీం విష్ణువామాంకసంస్థాం శ్రీమత్సౌభాగ్యజననీం స్తౌమి లక్ష్మీం సనాతనీం సర్వకామఫలావాప్తి సాధనైకసుఖావహాం స్మరామి నిత్యం దేవేసి త్వయా ప్రేరితమానసః త్వదాజ్ఞాం శిరసా ధృత్వా భజామి పరమేశ్వరీం. సమస్త సంపత్సుఖదాం మహాశ్రియం సమస్త సౌభాగ్యకరీం మహాశ్రియం సమస్త కళ్యాణకరీం మహాశ్రియం భజామ్యహం జ్ఞానకరీం మహాశ్రియం విజ్ఞాన సంపత్సుఖదాం సనాతనీం విచిత్రవాగ్భూతికరీం మనోహరాం అనంత సమ్మోద సుఖప్రదాయినీం నమామ్యహం భూతికరీం హరిప్రియాం. సమస్తభూతాంతర సంస్థితాత్వం సమస్తభోక్తృశ్వరి విశ్వరూపే తన్నాస్తి యత్వ్యతిరిక్తవస్తు త్వత్పాదపద్మం ప్రణమామ్యహం శ్రీః. దారిద్ర్యదుఃఖౌగతమోపహంత్రీ త్వత్పాదపద్మం మయి సన్నిధత్స్వ. దీనార్తివిచ్ఛేదనహేతుభూతైః కృపాకటాక్షైరభిషించ మాం శ్రీః. అంబ ప్రసీద కరుణాసుధయార్ద్రదృష్ట్యా మాం త్వత్కృపాద్రవిణగేహమిమం కురుష్వ. ఆలోకయ ప్రణతహృద్గతశోకహంత్రీ త్వత్పాదపద్మయుగళం ప్రణమామ్యహం శ్రీః. శాంత్యై నమోస్తు శరణాగతరక్షణాయై కాంత్యై నమోస్తు కమనీయగుణాశ్రయాయై క్షాంత్యై నమోస్తు దురితక్షయకారణాయై దాత్ర్యై నమోస్తు ధనధాన్యసమృద్ధిదాయై శక్త్యై నమోస్తు శశిశేఖరసంస్తుతాయై రత్యై నమోస్తు రజనీకరసోదరాయై భక్త్యై నమోస్తు భవసాగరతారకాయై మత్యై నమోస్తు మధుసూదనవల్లభాయై లక్ష్మ్యై నమోస్తు శుభలక్షణలక్షితాయై సిద్ధ్యై నమోస్తు శివసిద్ధసుపూజితాయై
धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै धात्र्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते लिलेखनिटिले विधिर्मम लिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरफले स्फुटं कमलवासिनी श्रीरिमां समर्पय समुद्रिकां सकलभाग्यसंसूचिकाम् कलयाते यथा देवी जीवन्ति सचराचराः तथा सम्पत्करे लक्ष्मी सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवे नित्यं स्वकलां संन्यवेशयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पय सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम् मुदास्तां मत्फाले परमपदलक्ष्मीः स्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियः श्वेतद्वीपे निवसतु कला मे स्वकरयोः तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत्
सूर्याचन्द्रमसौ यावल्लक्ष्मीपतिः श्रियाः सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीर्महालक्ष्मी त्वत्कलामयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदा मेस्तु त्वत्कलामयि संस्थिता अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभायधा वितनोतु मम श्रेयस्त्वत्कलामयि संस्थिता ऐश्वर्यमङ्गलोत्पत्तिस्त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवि त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते पुनासि मां त्वत्कलयैव यस्मादतः समागच्छ ममाग्रतस्त्वम् परं पदं श्रेर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय सत्यलोकस्थिते लक्ष्मी त्वं ममागच्छ सन्निधिम् वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवा त्वत्कृपादृष्टिसुधया सततं मां विलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरण्मये समागच्छ समागच्छ स्थित्वासु पुरतो मम स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्नहृदया भव श्रीधरे श्रीमहाभूते त्वदन्तस्थं महानिधिम् शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुधे वसुदोग्ध्रिकृपामये त्वत्कुक्षिगतसर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगतहेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भव मनोवेगाच्छीघ्रमागच्छ मे पुरः मा वत्सभैरिहेत्युक्त्वा कामं गौरिवरक्ष माम् देवी शीघ्रं समागच्छ धरणीगर्भसंस्थिते मातस्त्वद्भृत्यभृत्योऽहं मृगये त्वां कुतूहलात्
उत्तिष्ठ जागृहि त्वं मे समुत्तिष्ठ सुजागृहि अक्षयान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः समुन्नतानना भूत्वा समाधेहि धरान्तरात् मत्सन्निधिं समागच्छ मदाहितकृपारसात् प्रसीद श्रेयसां दोग्ध्री लक्ष्मीर्मे नयनाग्रतः अत्रोपविश लक्ष्मीत्वं स्थिरा भव हिरण्मये सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव अनीतांस्तु तथा देवी निधीन् मे सम्प्रदर्शय अद्य क्षणेन सहसा दत्वा संरक्ष मां सदा मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवि महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजम्बूनदप्रभे प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय लक्ष्मीर्भुवङ्गता भासि यत्र यत्र हिरण्मयी तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयि मम मूर्धनि ते हस्तमविलम्बितमर्पय फलद्भाग्योदये लक्ष्मि समस्तपुरवासिनी प्रसीद मे महालक्ष्मि परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तैः समागच्छ मुदान्विते समागच्छ समागच्छ ममाग्रे भव सुस्थिरा करुणारसनिष्यन्द नेत्रद्वयविलासिनी सन्निधत्स्व महालक्ष्मि त्वत्पाणिं मम मस्तके करुणासुधया मां त्वमभिषिञ्च्य स्थिरं कुरु सर्वराजगृहे लक्ष्मि समागच्छ बलान्विते स्थित्वा सुपुरतो मेद्य प्रसादेनाभयं कुरु सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजगृहे लक्ष्मि त्वत्कलामयि तिष्ठतु आद्यादिश्रीमहालक्ष्मि विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं प्रसीद मे महालक्ष्मि सुप्रसीद महाशिवे अचला भव सम्प्रीत्या सुस्थिरा भव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावच्चन्द्रदिवाकरौ यावद्विष्णुश्च यावत्त्वं तावत् कुरु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दयाते मय्येव वर्धतामभिवर्धताम्
यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्रीः विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दयासुवृद्धिं कुरुतां मयि श्रीः सुवर्णवृद्धिं कुरु मे गृहे श्रीः न मां त्यजेधाः श्रितकल्पवल्लि सद्भक्तचिन्तामणिकामधेनो विश्वस्य मातर्भव सुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकारनिराकृतिस्त्वम् त्वया धृताश्चाब्जभवाण्डसङ्घाः चित्रं चरित्रं तव देवि विष्णोः ब्रह्मा रुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम् अम्ब त्वद्वत्सवाक्यानि सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम् भवतीं शरणं गत्वा कृतार्थाः स्युः पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे अनन्ता नित्यसुखिनस्त्वद्भक्तास्त्वत्परायणाः इति वेदप्रमाणाद्धि देवि त्वां शरणं व्रजे तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य प्राणान् सन्धारयाम्यहम् त्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामः स्यात्तावद्देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न जीवन्तीह जलजा जलं त्यक्त्वा जलग्रहाः यथा हि पुत्रवात्सल्यात् जननी प्रस्नुतस्तनी वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला यदि स्यां तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोधरस्तन्यसुधाभिरभिषिञ्च माम् मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये विधिनाहं
न सृष्टश्चेन्न स्यात्तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य वृद्धोदयः कृपामदग्रजा किं ते अहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवि दयानिधे माता पिता त्वं गुरु सद्गतिः श्रीः त्वमेव सञ्जीवन हेतुभूता अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञानसुखैकदोग्ध्री अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना अशेषवाग्जाड्यमलापहन्त्री नवं नवं स्पष्टसुवाक्प्रदायिनी ममेह जिह्वाग्रसुरङ्गनर्तकी भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्ततेजश्चय भासमाना विष्णुप्रिये त्वं भवदीप्यमाना वाग्देवता मे नयने प्रसन्ना सर्वप्रदर्शे सकलार्धदे त्वं प्रभासु लावण्य दयाप्रदोग्ध्री सुवर्णदे त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना सर्वार्धदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना समस्तविघ्नौघ विनाशकारिणी समस्तभक्तोद्धरणे विचक्षणा अनन्तसौभाग्यसुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना देवि प्रसीद दयनीयतमाय मह्यम् देवाधिनाथ भवदेव गणाभिवन्द्ये मातस्तथैव भव सन्निहितादृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना मा वत्सभैरभयदानकरोऽर्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे मातः समर्पय मुदा करुणाकटाक्षम् माङ्गल्यबीजमिहनः सृज जन्ममातः कटाक्षैः कामधुक्तव मनस्तु चिन्तामणिः करः सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे भवे तव दयारसो मम रसायनं चान्वहम् मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशाः भीतो रमे त्वां शरणं प्रपद्ये अतः सदास्मिन् अभयप्रदात्वम् सहैव पत्या मयि सन्निधेः कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्ते कलामयि रसेन रसायनेन आस्तां यतो मम
शिरः करदृष्टिपादः स्पृष्टाः सुवर्णवपुषः स्थिरजङ्गमाः स्युः आद्यादिविष्णोः स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निधेः आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात् आद्यादिलक्ष्मी हृदयं पठेद्यः स राज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि भवेद्धनाढ्यः तदन्वये श्रीः स्थिरतां प्रयाति यस्य स्मरणमात्रेण तुष्टा स्याद्विष्णुवल्लभा तस्याभीष्टं ददत्यासु तं पालयति पुत्रवत् इदं रहस्यं हृदयं सर्वकामफलप्रदम् जपः 500 तु पुरश्चरणमुच्यते त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुयाद्वापि स याति परमां श्रियम् महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा 5 वारं धनी भवेत् अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयं नरेण वाधवा नार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तद्वंसे मन्दभाग्यो न जायते य आश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहिते सुभक्त्या पठेत्तधैकोत्तरवारवृद्धिया लभेत्स सौवर्णमयीं सुवृष्टिम् य एकभक्तोऽन्वहमेकवर्षम् विशुद्धधीः 70 वारजापि स मन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्षशताधिकश्रीः श्रीसाङ्घ्रिभक्तिं हरिदासदास्यम् प्रसन्नमन्त्रार्धदृढैकनिष्ठाम् गुरोः स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्रीः पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्धसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगम् प्रदेहि मे लक्ष्मि पुनः पुनस्त्वं वादार्धसिद्धिं बहुलोकवश्यं वयः स्थिरत्वं ललना सुभोगम् पौत्रादिलब्धिं सकलार्धसिद्धिं प्रदेहि मे भार्गवि जन्मजन्मनि सुवर्णवृद्धिं कुरु मे गृहे श्रीः सुधान्यवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः ध्यायेल्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासाम् विद्युद्वर्णाम्बरवरधरां भूषणाढ्यां सुशोभाम् बीजापूरं सरसिजयुगं बिभ्रतीं स्वर्णपात्रम् भर्त्रायुक्तां मुहुरभयदां मह्यमप्यच्युतश्रीः
गुह्यातिगुह्यगोप्त्रे त्वं गृहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देवि त्वत्प्रसादान्मयि स्थिता। इति श्री अथर्वणरहस्ये श्रीलक्ष्मीहृदयस्तोत्रम् सम्पूर्णम्। శ్రీ నారాయణ హృదయ స్తోత్రం ఎంతో చిన్నదైన ఈ స్తోత్రము మహిమాన్వితమైనది. ఎవరైతే ప్రతినిత్యము శ్రీ లక్ష్మీ హృదయ పారాయణం చేసి శ్రీ నారాయణ హృదయ పారాయణం చేస్తారో వారికి శ్రీ లక్ష్మీనారాయణుల కృప అనంతంగా లభిస్తుంది. ఈ అవకాశాన్ని అందరూ సద్వినియోగపరచుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. శ్రీ లక్ష్మీనారాయణ కృపా కటాక్ష సిద్ధిరస్తు. ఉద్యద్ ఆదిత్య సంకాశం పీతవాసం చతుర్భుజం శంఖచక్ర గదాపాణిం ధ్యాయేల్లక్ష్మీపతిం హరిం త్రైలోక్యాధారచక్రం తదుపరి కమఠం తత్ర చానంతభోగి తన్మధ్యే భూమి పద్మాంకుశ శిఖరదళం కర్ణికాభూతమేరుం తత్రస్థం శాంతమూర్తిం మణిమయమకుటం కుండలోద్భాసితాంగం లక్ష్మీనారాయణాఖ్యం సరసిజనయనం సంతతం చింతయామి. ఓం నారాయణః పరం జ్యోతిరాత్మా నారాయణః పరః నారాయణః పరం బ్రహ్మ నారాయణ నమోస్తుతే. నారాయణః పరో దేవో ధాతా నారాయణః పరః నారాయణః పరో ధాతా నారాయణ నమోస్తుతే. నారాయణః పరం ధామ ధ్యానం నారాయణః పరః నారాయణః పరో ధర్మో నారాయణ నమోస్తుతే. నారాయణః పరో దేవో విద్యా నారాయణః పరః విశ్వం నారాయణః సాక్షాన్నారాయణ నమోస్తుతే. నారాయణాద్విధిర్జాతో జాతో నారాయణాద్భవః జాతో నారాయణాదింద్రో నారాయణ నమోస్తుతే. రవిర్నారాయణస్తేజః చంద్రో నారాయణో మహః వహ్నిర్నారాయణః సాక్షాన్నారాయణ నమోస్తుతే. నారాయణ ఉపాస్యః స్యాద్గురుర్నారాయణః పరః నారాయణః పరో బోధో నారాయణ నమోస్తుతే. నారాయణః ఫలం ముఖ్యం సిద్ధిర్నారాయణః సుఖం హరిర్నారాయణః శుద్ధిర్నారాయణ నమోస్తుతే. నిగమా వేదితానంత కళ్యాణ గుణవారిధే నారాయణ నమస్తేస్తు నరకారణవతారక జన్మ మృత్యు జరా వ్యాధి పారతంత్ర్యాదిభిః సదా దోషైరస్పృష్టరూపాయ నారాయణ నమోస్తుతే. వేదశాస్త్రార్థ విజ్ఞాన సాధ్య భక్త్యేకగోచర నారాయణ నమస్తేస్తు మాముద్ధర భవార్ణవాత్
नित्यानन्दमहोदार परात्परजगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तमखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः धर्मार्थ काममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि जनपावनम् नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्धकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम् त्वदधिष्ठानमात्रेण सा वै सर्वार्धकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो मनःस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वधा सर्वदा विभो पापिनामहमेकाग्रो दयाळूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात् तव दयाळुता आमयो वा न सृष्टश्चेदौषधस्य हृदोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव फलश्रुतिः प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चेत्तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ
जप्त्वा ततः परम् लक्ष्मीहृदयकं स्तोत्रम् जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वद्धोमादिकं कुर्यादेतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम् सर्वान् कामान् अवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रम् प्राप्तं ब्रह्मादिभिः पुरा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेतु सुधीः तस्मात् सर्वप्रयत्नेन साधयेतु गोपयेतु सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकम् भूतपैशाचवेतालभयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये उत्तरभागे श्रीनारायणहृदयम् श्री लक्ष्मीनारायण परिपूर्ण कटाक्ष सिद्धिरस्तु।